या विद्या शिवकेशवजनी या वै जन्मनि या ब्रह्मादिविरयुधं सानन्दसन्ध्वनि या पञ्चप्रणाली वितरणी या चित्कला मालिनी चिरूपी परदेवता भगवती श्रीराजराजेश्वरी। भगवती श्रीराजेश्वरी नमः। भगवती श्री महिषासुरमर्दिनी नमः। भगवती श्री पराशरपराशरदेवे नमः। भगवती श्री बगलामुखी नमो नमः। ॐ ह्रीं वटगाय वटधारणाय कुरुकुरु वटगासिंहं नमः शिवाय वटुभैरवाय नमः। कुलदेवताभ्य नमः। श्रीदेवताभ्य नमः। वटुकभैरवाय नमः। नागदेवताभ्य नमः। नरसिंहदेवताभ्य नमः। चेतपालदेवताभ्य नमः। गण्यादेवताभ्य नमः। एकादशरुद्रेभ्यो नमः। पितृदेवताभ्य नमः। हरि ओम सर्वेभ्यो देवेभ्यो नमो नमः। भगवती श्री राजराजेश्वरी नमो नमः। हे माँ हे माँ हे माँ।